ॐ सावित्रये नमः। ॐ पतिव्रतायै नमः। ॐ सत्यवानप्रियायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ तपस्विन्यै नमः। ॐ सतीस्वरूपिण्यै नमः। ॐ सत्यधर्मपरायणायै नमः। ॐ यमविजयिन्यै नमः। ॐ अखण्डसौभाग्यदायिन्यै नमः। ॐ तेजस्विन्यै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ करुणामय्यै नमः। ॐ भक्तवत्सलायै नमः। ॐ शुभप्रदायै नमः। ॐ कल्याण्यै नमः। ॐ सत्यव्रतायै नमः। ॐ श्रद्धामय्यै नमः। ॐ ज्ञानदायिन्यै नमः। ॐ मोक्षप्रदायै नमः। ॐ धर्मपत्नीस्वरूपिण्यै नमः। ॐ पतिप्राणायै नमः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ मङ्गलप्रदायै नमः। ॐ यशस्विन्यै नमः। ॐ पुण्यदायिन्यै नमः। ॐ भक्तरक्षिण्यै नमः। ॐ तपःशक्त्यै नमः। ॐ शीलवत्यै नमः। ॐ विनयशीलायै नमः। ॐ धर्मचारिण्यै नमः। ॐ सत्यशीलायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ प्रेममय्यै नमः। ॐ कृपामय्यै नमः। ॐ भवरोगहरायै नमः। ॐ दुःखनाशिन्यै नमः। ॐ पुण्यशीलायै नमः। ॐ पतिरक्षिण्यै नमः। ॐ आयुष्यप्रदायै नमः। ॐ व्रतधारिण्यै नमः। ॐ आदर्शभार्यायै नमः। ॐ सत्यसङ्कल्पायै नमः। ॐ धर्मसंरक्षिण्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ तपोधनायै नमः। ॐ सदाचारण्यै नमः। ॐ सौम्यरूपिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ पुण्यमूर्त्यै नमः। ॐ दिव्यतेजसे नमः। ॐ सत्यवानाय नमः। ॐ धर्मात्मने नमः। ॐ सत्यप्रियाय नमः। ॐ वनवासिने नमः। ॐ तपस्विने नमः। ॐ सतीपतये नमः। ॐ वीराय नमः। ॐ धैर्यवानाय नमः। ॐ पुण्यात्मने नमः। ॐ सत्यशीलाय नमः। ॐ विनयिने नमः। ॐ करुणामय्याय नमः। ॐ धर्मपालकाय नमः। ॐ भक्तप्रियाय नमः। ॐ कुलदीपकाय नमः। ॐ शूरवीराय नमः। ॐ तेजस्विने नमः। ॐ सद्गुणसागराय नमः। ॐ शान्तस्वभावाय नमः। ॐ प्रेममयाय नमः। ॐ आयुष्मते नमः। ॐ वनप्रियाय नमः। ॐ सत्यपारायणाय नमः। ॐ धर्मरक्षिणे नमः। ॐ यशस्विने नमः। ॐ पुण्यदायिने नमः। ॐ कुलभूषणाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सदाचारिणे नमः। ॐ सरलस्वभावाय नमः। ॐ दयालवे नमः। ॐ आदर्शपतये नमः। ॐ तपोनिष्ठाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मज्ञाय नमः। ॐ सौम्यरूपाय नमः। ॐ शुभङ्कराय नमः। ॐ मङ्गलमयाय नमः। ॐ कल्याणकराय नमः। ॐ श्रद्धावानाय नमः। ॐ भक्तिरसिकाय नमः। ॐ तेजोमयाय नमः। ॐ सद्पुरुषाय नमः। ॐ गुणनिधये नमः। ॐ धर्मशीलाय नमः। ॐ स्नेहमयाय नमः। ॐ शान्तिस्वरूपाय नमः। ॐ आदर्शजीवनाय नमः। ॐ सत्यधर्मपालकाय नमः। ॐ पुण्यकीर्तये नमः। ॐ व्रतप्रियाय नमः। ॐ सदाभावनाय नमः। ॐ अखण्डसौभाग्यनाथाय नमः। ॐ भक्तरक्षकाय नमः। ॐ दिव्यपुरुषाय नमः। ॐ मोक्षदायिने नमः। ॐ धर्ममूर्तये नमः। ॐ सत्यवान् सावित्रये नमः। ॐ सावित्रये नमः। ॐ पतिव्रतायै नमः। ॐ सत्यवानप्रियायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ तपस्विन्यै नमः। ॐ सतीस्वरूपिण्यै नमः। ॐ सत्यधर्मपरायणायै नमः। ॐ यमविजयिन्यै नमः। ॐ अखण्डसौभाग्यदायिन्यै नमः। ॐ तेजस्विन्यै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ करुणामय्यै नमः। ॐ भक्तवत्सलायै नमः। ॐ शुभप्रदायै नमः। ॐ कल्याण्यै नमः। ॐ सत्यव्रतायै नमः। ॐ श्रद्धामय्यै नमः। ॐ ज्ञानदायिन्यै नमः। ॐ मोक्षप्रदायै नमः। ॐ धर्मपत्नीस्वरूपिण्यै नमः। ॐ पतिप्राणायै नमः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ मङ्गलप्रदायै नमः। ॐ यशस्विन्यै नमः। ॐ पुण्यदायिन्यै नमः। ॐ भक्तरक्षिण्यै नमः। ॐ तपःशक्त्यै नमः। ॐ शीलवत्यै नमः। ॐ विनयशीलायै नमः। ॐ धर्मचारिण्यै नमः। ॐ सत्यशीलायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ प्रेममय्यै नमः। ॐ कृपामय्यै नमः। ॐ भवरोगहरायै नमः। ॐ दुःखनाशिन्यै नमः। ॐ पुण्यशीलायै नमः। ॐ पतिरक्षिण्यै नमः। ॐ आयुष्यप्रदायै नमः। ॐ व्रतधारिण्यै नमः। ॐ आदर्शभार्यायै नमः। ॐ सत्यसङ्कल्पायै नमः। ॐ धर्मसंरक्षिण्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ तपोधनायै नमः। ॐ सदाचारिण्यै नमः। ॐ सौम्यरूपिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ पुण्यमूर्त्यै नमः। ॐ दिव्यतेजसे नमः। ॐ सत्यवानाय नमः। ॐ धर्मात्मने नमः। ॐ सत्यप्रियाय नमः। ॐ वनवासिने नमः। ॐ तपस्विने नमः। ॐ सतीपतये नमः। ॐ वीराय नमः। ॐ धैर्यवानाय नमः। ॐ पुण्यात्मने नमः। ॐ सत्यशीलाय नमः। ॐ विनयिने नमः। ॐ करुणामय्याय नमः। ॐ धर्मपालकाय नमः। ॐ भक्तप्रियाय नमः। ॐ कुलदीपकाय नमः। ॐ शूरवीराय नमः। ॐ तेजस्विने नमः। ॐ सद्गुणसागराय नमः। ॐ शान्तस्वभावाय नमः। ॐ प्रेममयाय नमः। ॐ आयुष्मते नमः। ॐ वनप्रियाय नमः। ॐ सत्यपारायणाय नमः। ॐ धर्मरक्षिणे नमः। ॐ यशस्विने नमः। ॐ पुण्यदायिने नमः। ॐ कुलभूषणाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सदाचारिणे नमः। ॐ सरलस्वभावाय नमः। ॐ दयालवे नमः। ॐ आदर्शपतये नमः। ॐ तपोनिष्ठाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मज्ञाय नमः। ॐ सौम्यरूपाय नमः। ॐ शुभङ्कराय नमः। ॐ मङ्गलमयाय नमः। ॐ कल्याणकराय नमः। ॐ श्रद्धावानाय नमः। ॐ भक्तिरसिकाय नमः। ॐ तेजोमयाय नमः। ॐ सद्पुरुषाय नमः। ॐ गुणनिधये नमः। ॐ धर्मशीलाय नमः। ॐ स्नेहमयाय नमः। ॐ शान्तिस्वरूपाय नमः। ॐ आदर्शजीवनाय नमः। ॐ सत्यधर्मपालकाय नमः। ॐ पुण्यकीर्तये नमः। ॐ व्रतप्रियाय नमः। ॐ सदाभावनाय नमः। ॐ अखण्डसौभाग्यनाथाय नमः। ॐ भक्तरक्षकाय नमः। ॐ दिव्यपुरुषाय नमः। ॐ मोक्षदायिने नमः। ॐ धर्ममूर्तये नमः। ॐ सत्यवान् सावित्रये नमः। ॐ सावित्रये नमः। ॐ पतिव्रतायै नमः। ॐ सत्यवानप्रियायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ तपस्विन्यै नमः। ॐ सतीस्वरूपिण्यै नमः। ॐ सत्यधर्मपरायणायै नमः। ॐ यमविजयिन्यै नमः। ॐ अखण्डसौभाग्यदायिन्यै नमः। ॐ तेजस्विन्यै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ करुणामय्यै नमः। ॐ भक्तवत्सलायै नमः। ॐ शुभप्रदायै नमः। ॐ कल्याण्यै नमः। ॐ सत्यव्रतायै नमः। ॐ श्रद्धामय्यै नमः। ॐ ज्ञानदायिन्यै नमः। ॐ मोक्षप्रदायै नमः। ॐ धर्मपत्नीस्वरूपिण्यै नमः। ॐ पतिप्राणायै नमः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ मङ्गलप्रदायै नमः। ॐ यशस्विन्यै नमः। ॐ पुण्यदायिन्यै नमः। ॐ भक्तरक्षिण्यै नमः। ॐ तपःशक्त्यै नमः। ॐ शीलवत्यै नमः। ॐ विनयशीलायै नमः। ॐ धर्मचारिण्यै नमः। ॐ सत्यशीलायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ प्रेममय्यै नमः। ॐ कृपामय्यै नमः। ॐ भवरोगहरायै नमः। ॐ दुःखनाशिन्यै नमः। ॐ पुण्यशीलायै नमः। ॐ पतिरक्षिण्यै नमः। ॐ आयुष्यप्रदायै नमः। ॐ व्रतधारिण्यै नमः। ॐ आदर्शभार्यायै नमः। ॐ सत्यसङ्कल्पायै नमः। ॐ धर्मसंरक्षिण्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ तपोधनायै नमः। ॐ सदाचारण्यै नमः। ॐ सौम्यरूपिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ पुण्यमूर्त्यै नमः। ॐ दिव्यतेजसे नमः। ॐ सत्यवानाय नमः। ॐ धर्मात्मने नमः। ॐ सत्यप्रियाय नमः। ॐ वनवासिने नमः। ॐ तपस्विने नमः। ॐ सतीपतये नमः। ॐ वीराय नमः। ॐ धैर्यवानाय नमः। ॐ पुण्यात्मने नमः। ॐ सत्यशीलाय नमः। ॐ विनयिने नमः। ॐ करुणामय्याय नमः। ॐ धर्मपालकाय नमः। ॐ भक्तप्रियाय नमः। ॐ कुलदीपकाय नमः। ॐ शूरवीराय नमः। ॐ तेजस्विने नमः। ॐ सद्गुणसागराय नमः। ॐ शान्तस्वभावाय नमः। ॐ प्रेममयाय नमः। ॐ आयुष्मते नमः। ॐ वनप्रियाय नमः। ॐ सत्यपारायणाय नमः। ॐ धर्मरक्षिणे नमः। ॐ यशस्विने नमः। ॐ पुण्यदायिने नमः। ॐ कुलभूषणाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सदाचारिणे नमः। ॐ सरलस्वभावाय नमः। ॐ दयालवे नमः। ॐ आदर्शपतये नमः। ॐ तपोनिष्ठाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मज्ञाय नमः। ॐ सौम्यरूपाय नमः। ॐ शुभङ्कराय नमः। ॐ मङ्गलमयाय नमः। ॐ कल्याणकराय नमः। ॐ श्रद्धावानाय नमः। ॐ भक्तिरसिकाय नमः। ॐ तेजोमयाय नमः। ॐ सद्पुरुषाय नमः। ॐ गुणनिधये नमः। ॐ धर्मशीलाय नमः। ॐ स्नेहमयाय नमः। ॐ शान्तिस्वरूपाय नमः। ॐ आदर्शजीवनाय नमः। ॐ सत्यधर्मपालकाय नमः। ॐ पुण्यकीर्तये नमः। ॐ व्रतप्रियाय नमः। ॐ सदाभावनाय नमः। ॐ अखण्डसौभाग्यनाथाय नमः। ॐ भक्तरक्षकाय नमः। ॐ दिव्यपुरुषाय नमः। ॐ मोक्षदायिने नमः। ॐ धर्ममूर्तये नमः। ॐ सत्यवान् सावित्रये नमः। ॐ सावित्रये नमः। ॐ पतिव्रतायै नमः। ॐ सत्यवानप्रियायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ तपस्विन्यै नमः। ॐ सतीस्वरूपिण्यै नमः। ॐ सत्यधर्मपरायणायै नमः। ॐ यमविजयिन्यै नमः। ॐ अखण्डसौभाग्यदायिन्यै नमः। ॐ तेजस्विन्यै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ करुणामय्यै नमः। ॐ भक्तवत्सलायै नमः। ॐ शुभप्रदायै नमः। ॐ कल्याण्यै नमः। ॐ सत्यव्रतायै नमः। ॐ श्रद्धामय्यै नमः। ॐ ज्ञानदायिन्यै नमः। ॐ मोक्षप्रदायै नमः। ॐ धर्मपत्नीस्वरूपिण्यै नमः। ॐ पतिप्राणायै नमः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ मङ्गलप्रदायै नमः। ॐ यशस्विन्यै नमः। ॐ पुण्यदायिन्यै नमः। ॐ भक्तरक्षिण्यै नमः। ॐ तपःशक्त्यै नमः। ॐ शीलवत्यै नमः। ॐ विनयशीलायै नमः। ॐ धर्मचारिण्यै नमः। ॐ सत्यशीलायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ प्रेममय्यै नमः। ॐ कृपामय्यै नमः। ॐ भवरोगहरायै नमः। ॐ दुःखनाशिन्यै नमः। ॐ पुण्यशीलायै नमः। ॐ पतिरक्षिण्यै नमः। ॐ आयुष्यप्रदायै नमः। ॐ व्रतधारण्यै नमः। ॐ आदर्शभार्यायै नमः। ॐ सत्यसङ्कल्पायै नमः। ॐ धर्मसंरक्षिण्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ तपोधनायै नमः। ॐ सदाचारण्यै नमः। ॐ सौम्यरूपिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ पुण्यमूर्त्यै नमः। ॐ दिव्यतेजसे नमः। ॐ सत्यवानाय नमः। ॐ धर्मात्मने नमः। ॐ सत्यप्रियाय नमः। ॐ वनवासिने नमः। ॐ तपस्विने नमः। ॐ सतीपतये नमः। ॐ वीराय नमः। ॐ धैर्यवानाय नमः। ॐ पुण्यात्मने नमः। ॐ सत्यशीलाय नमः। ॐ विनयिने नमः। ॐ करुणामय्याय नमः। ॐ धर्मपालकाय नमः। ॐ भक्तप्रियाय नमः। ॐ कुलदीपकाय नमः। ॐ शूरवीराय नमः। ॐ तेजस्विने नमः। ॐ सद्गुणसागराय नमः। ॐ शान्तस्वभावाय नमः। ॐ प्रेममयाय नमः। ॐ आयुष्मते नमः। ॐ वनप्रियाय नमः। ॐ सत्यपारायणाय नमः। ॐ धर्मरक्षिणे नमः। ॐ यशस्विने नमः। ॐ पुण्यदायिने नमः। ॐ कुलभूषणाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सदाचारिणे नमः। ॐ सरलस्वभावाय नमः। ॐ दयालवे नमः। ॐ आदर्शपतये नमः। ॐ तपोनिष्ठाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मज्ञाय नमः। ॐ सौम्यरूपाय नमः। ॐ शुभङ्कराय नमः। ॐ मङ्गलमयाय नमः। ॐ कल्याणकराय नमः। ॐ श्रद्धावानाय नमः। ॐ भक्तिरसिकाय नमः। ॐ तेजोमयाय नमः। ॐ सद्पुरुषाय नमः। ॐ गुणनिधये नमः। ॐ धर्मशीलाय नमः। ॐ स्नेहमयाय नमः। ॐ शान्तिस्वरूपाय नमः। ॐ आदर्शजीवनाय नमः। ॐ सत्यधर्मपालकाय नमः। ॐ पुण्यकीर्तये नमः। ॐ व्रतप्रियाय नमः। ॐ सदाभावनाय नमः। ॐ अखण्डसौभाग्यनाथाय नमः। ॐ भक्तरक्षकाय नमः। ॐ दिव्यपुरुषाय नमः। ॐ मोक्षदायिने नमः। ॐ धर्ममूर्तये नमः। ॐ सत्यवान् सावित्रये नमः। ॐ सावित्रये नमः। ॐ पतिव्रतायै नमः। ॐ सत्यवानप्रियायै नमः। ॐ धर्मनिष्ठायै नमः। ॐ तपस्विन्यै नमः। ॐ सतीस्वरूपिण्यै नमः। ॐ सत्यधर्मपरायणायै नमः। ॐ यमविजयिन्यै नमः। ॐ अखण्डसौभाग्यदायिन्यै नमः। ॐ तेजस्विन्यै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ करुणामय्यै नमः। ॐ भक्तवत्सलायै नमः। ॐ शुभप्रदायै नमः। ॐ कल्याण्यै नमः। ॐ सत्यव्रतायै नमः। ॐ श्रद्धामय्यै नमः। ॐ ज्ञानदायिन्यै नमः। ॐ मोक्षप्रदायै नमः। ॐ धर्मपत्नीस्वरूपिण्यै नमः। ॐ पतिप्राणायै नमः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ मङ्गलप्रदायै नमः। ॐ यशस्विन्यै नमः। ॐ पुण्यदायिन्यै नमः। ॐ भक्तरक्षिण्यै नमः। ॐ तपःशक्त्यै नमः। ॐ शीलवत्यै नमः। ॐ विनयशीलायै नमः। ॐ धर्मचारिण्यै नमः। ॐ सत्यशीलायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ प्रेममय्यै नमः। ॐ कृपामय्यै नमः। ॐ भवरोगहरायै नमः। ॐ दुःखनाशिन्यै नमः। ॐ पुण्यशीलायै नमः। ॐ पतिरक्षिण्यै नमः। ॐ आयुष्यप्रदायै नमः। ॐ व्रतधारण्यै नमः। ॐ आदर्शभार्यायै नमः। ॐ सत्यसङ्कल्पायै नमः। ॐ धर्मसंरक्षिण्यै नमः। ॐ भक्तिप्रियायै नमः। ॐ तपोधनायै नमः। ॐ सदाचारण्यै नमः। ॐ सौम्यरूपिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ पुण्यमूर्त्यै नमः। ॐ दिव्यतेजसे नमः। ॐ सत्यवानाय नमः। ॐ धर्मात्मने नमः। ॐ सत्यप्रियाय नमः। ॐ वनवासिने नमः। ॐ तपस्विने नमः। ॐ सतीपतये नमः। ॐ वीराय नमः। ॐ धैर्यवानाय नमः। ॐ पुण्यात्मने नमः। ॐ सत्यशीलाय नमः। ॐ विनयिने नमः। ॐ करुणामय्याय नमः। ॐ धर्मपालकाय नमः। ॐ भक्तप्रियाय नमः। ॐ कुलदीपकाय नमः। ॐ शूरवीराय नमः। ॐ तेजस्विने नमः। ॐ सद्गुणसागराय नमः। ॐ शान्तस्वभावाय नमः। ॐ प्रेममयाय नमः। ॐ आयुष्मते नमः। ॐ वनप्रियाय नमः। ॐ सत्यपारायणाय नमः। ॐ धर्मरक्षिणे नमः। ॐ यशस्विने नमः। ॐ पुण्यदायिने नमः। ॐ कुलभूषणाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सदाचारिणे नमः। ॐ सरलस्वभावाय नमः। ॐ दयालवे नमः। ॐ आदर्शपतये नमः। ॐ तपोनिष्ठाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मज्ञाय नमः। ॐ सौम्यरूपाय नमः। ॐ शुभङ्कराय नमः। ॐ मङ्गलमयाय नमः। ॐ कल्याणकराय नमः। ॐ श्रद्धावानाय नमः। ॐ भक्तिरसिकाय नमः। ॐ तेजोमयाय नमः। ॐ सद्पुरुषाय नमः। ॐ गुणनिधये नमः। ॐ धर्मशीलाय नमः। ॐ स्नेहमयाय नमः। ॐ शान्तिस्वरूपाय नमः। ॐ आदर्शजीवनाय नमः। ॐ सत्यधर्मपालकाय नमः। ॐ पुण्यकीर्तये नमः। ॐ व्रतप्रियाय नमः। ॐ सदाभावनाय नमः। ॐ अखण्डसौभाग्यनाथाय नमः। ॐ भक्तरक्षकाय नमः। ॐ दिव्यपुरुषाय नमः। ॐ मोक्षदायिने नमः। ॐ धर्ममूर्तये नमः। ॐ सत्यवान् सावित्रये नमः।